नमो नमः एकं स्मरणीयं वचनं वर्तते। यः आत्मानं नाशयति सः परान् नाशयति। चिन्तयन्तु, कश्चित् काचित् वा आलस्यगुणेन परिपूर्णा वर्तते, असावधानता तस्यां च वर्तते, सर्वे दुर्गुणाः वर्तन्ते। अतः आत्मनिर्माणं न भवति। आलस्यगुणात् एव अज्ञानता वर्तते, अज्ञानता कारणात् एव निर्बोधता, न बोधशक्तिः संवर्धते। तत्र आत्मनिर्माणं न सम्भवति, आत्मनाशः भवति। यस्य आत्मनाशः भवति सः परान् अन्यान् अपि नाशयति। अर्थात् अन्येषां कृते एतादृशः मानवः कलङ्करूपेण तिष्ठति। अतः आत्मनाशः न कदापि कर्तव्यम् अस्माभिः। आत्मनः ये सद्गुणाः सन्ति, सद्गुणानां विकासः कथं भविष्यति तस्मिन् विषये अस्माभिः चिन्तनं, बहु सुन्दरचिन्तनम् एव कर्तव्यं। नमो नमः।